ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं केवलम हर्तासि न केवलं धर्तासि त्वमेव सर्वं खल्वितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवनोचानं मम शिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोद्वार्तात अवधरात्तात सर्वतोनान् पाहि पाहि सनन्तात त्वं वाग्मयस्तं चिन्मया त्वमानन्दमयस्तं ब्रह्ममय त्वं सच्चिदानन्दादित्यस्ति त्वं प्रत्यक्षं ब्रह्मासि त्वं भूमिरापो नलो त्वं ज्ञानमय विज्ञानमयसि सर्वं जगदिदं तत्तत्तिष्ठति तत्तो जायते सर्वं जगदिदं तत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयिमेष्यति त्वं भूमिरापो सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं वस्त्रत्रयातीतः त्वं देहत्रयातीतः त्वं मूलरहितोऽसि नित्यं त्वं चत्वारि त्वं शक्तित्रयात्मकः त्वं यज्ञदायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मया ब्रह्मभूभुस्वर करादि पूर्वोच्चार्य वर्णादिरन्तरम् अनुस्वार भर्तर अर्धेन्दुलसितं तारेण रुद्रम् एतत्र मनुष्यरूपम् अकारोपं मध्यमरूपम् भर्तर रूपम अनुस्वार शान्तिरूपं विन्दुरूपं नादसन्धानं सहिता सन्ति सैषा गणेश विद्या गणकऋषि निश्चित गायत्री छन्दः ॐ गणगणपतये नमः त्वमेव वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रक्तं दम्भोदरं च वर्णहस्ते बिभ्राणं भूषगध्वजं लक्तं रम्भोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गनं रक्तपुष्पे सुपूजितं दत्तानुकम्पिनं देवो जगत्कारिणम् अच्युतम् आविर्भूतं च शुष्टादो प्रकृते पुरुषात् परम् एयं दाति यो नित्यं जगत्काल स योगी योगिना नमो रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्नहे शिवसुताय वरदमूर्ते नमः गणपति बप्पा मोरया मंगलमूर्ति मोरया ओम